नमस्काराः बन्धवः। सिद्धांत कौमुद्याः भ्वादि प्रकरण पाठे अद्य 150-अधिक-100तमः पाठः प्रारभ्यते। विगते पाठे हेडबेष्टने इति पर्यन्तं धातूनां रूपाणि उक्तानि। ततः अग्रे वट भट परिभाषणे इत्यारभ्य यथाशक्यं केषाञ्चित् धातूनां रूपाणि वक्तुं प्रयत्यते। तत्र वट भट परिभाषणे इति यौ धातु अत्र उक्तौ तौ न पूर्वौ अपूर्वौ न स्तः इमौ धातु अपितु पूर्वं यौ पठितौ तयोरेव अनुवादः। पूर्वं वट वेष्टने इति पठितं, भट भृतौ इति च पठितं। तयोरेव पठितयोः परिभाषणे अर्थे अत्र मित्वार्थम् अनुवादः क्रियते। परिभाषणे अर्थे इमौ धातु मितौ भवतः। मित्वफलं मितां ह्रस्वः इति णौ उपधा ह्रस्वः। चिण्णमुलोर्दीर्घोऽन्यतरस्याम् इति चिण्परे णौ णमुल्परे च नौ विकल्पेन उपधा दीर्घः। तदर्थम् तदेव उच्यते ग्रंथकारेण वट वेष्टने भट भृतौ इति पठितयोः परिभाषणे मित्वार्थोऽनुवादः। अतः परिभाषणे अर्थे णिचि वटयति भटयति इति रूपं भवति। वेष्टने अर्थे भृतौ अर्थे च अनयोः धातुओः णिचि वाटयति भाटयति इति रूपं भवति। अन्यानि रूपाणि तो सर्वाणि तुल्यानि एव। अग्रे धातुरस्ति अणट नृत्तौ। अणोपदेशः वर्तते। अणोनः इति सूत्रेण उपदेशे अणकारस्य नकारादेशो भवति। तेन नट धातुः अस्ति। ओम अनयोः धात्वोः पूर्वोक्तयोः बट भट इत्यनयोः रूपाणि नोक्तानि। उच्यन्तां रूपाणि अपि बट धातोः वटति बवाट बवटतुः बवटुः वादित्वात् एत्वाभ्यास लोपौ न भवतः। अग्रे लुटि वटिता लिटि वटिष्यति लोटि वटतु लङि अवटत् विधिलिङि वटेत् आशीर्लिङि वट्यात् लुङि अवाटीत् अवटीत् अवटीत्। अतो हलादेर लघो इति वृद्धि विकल्पः। लृङि अवटिष्यत्। तथैव भट धातोः अपि भटति बभाट बभटतुः बभटुः भटिता भटिष्यति भटतु अभटत् भटेत् भट्यात् अभटीत् अभाटीत् अभटिष्यत्। अग्रे नट धातोः रूपाणि लटि नटति लिटि ननाट नेटतुः नेटुः एत्वाभ्यास लोपेन लुटि नटिता लिटि नटिष्यति लोटि नटतु लङि अनटत् विधिलिङि नटेत् आशीर्लिङि नट्यात् लुङि अनाटीत् अनटीत् लृङि अनटिष्यत्। इत्थमेव पूर्वमपि पठितम्। अणट नृत्तौ अनेनैव प्रकारेण अयं धातुः अस्मिन्नेव भ्वादिगणे घटादिगणात् पूर्वम् अपि पठितः अस्ति। तत्रापि रूपाणि उक्तानि सन्ति नटति इत्यादीनि। पुनः अत्र पाठः किमर्थः?
यथा अन्येषां धातूनां विषये उक्तम् अर्थ विशेषे मित्वार्थोनुवादः तथा तो अत्र वक्तुं न शक्यते यतोहि अस्य धातोः पूर्वम् अपि अस्मिन्नेव अर्थे पाठः अणट नृत्यौ एवमेव पाठः पुनः अत्रापि तथैव पाठः अर्थभेदो नास्ति पूर्व पठितस्य इदानीं पठितेन सह अर्थभेदाभावे कथं वक्तुं शक्यते यत् अर्थविशेषे मित्वार्थम् अनुवादः इति तथा तु न वक्तुं शक्यते तर्हि पुनः पाठेन किं भवति यदि धातुः एक एव अस्ति पूर्वं पठितः अणट नृत्यौ इदानीं घटादि मध्ये पठितः अणट नृत्यौ घटादि पाठात् मित्वं भवति मित्वात् अणौ परे उपधा ह्रस्वो भवति तर्हि धातुः एकः एव अस्ति अत्र पठितस्यापि भविष्यति तत्र पठितस्यापि भविष्यति धातु भेदो नास्ति अनुवादोऽपि नास्ति तर्हि किमर्थं पुनः पाठः पूर्वं पाठः किमर्थं कृतः अत्र पाठेनैव मित्संज्ञा मित्प्रयुक्तं कार्यं स्यादेव इति प्रश्नः अस्ति तस्य समाधानम् उच्यते तत् इत्थमेव पूर्वम् अपि पठितं तत्रायं विवेकः एकस्मिन्नेव अर्थे धातोः स्थानद्वये पाठः किमर्थः इति प्रश्नस्य समाधानम् उच्यते अयं विवेकः अस्ति विवेचनम् इदं क्रियते कः विवेकः पूर्वं पठितस्य नाट्यम् अर्थभेदो विविच्यते यद्यपि पूर्वम् अपि नृत्यौ इति उक्तम् अत्रापि नृत्यौ इति उच्यते परन्तु तस्य नृत्यरूपस्य अर्थस्य अत्र नृत्यरूपेण अर्थेन सह भेदः तत्र नृत्तिः अन्यार्थकः अत्र नृत्तिः अन्यार्थकः सः अन्यः अन्यः अर्थकः स विवेकः कः इति उच्यते पूर्वं पठितस्य नाट्यम् अर्थः पूर्वं यदुक्तं नट नृत्यौ इति तत्र नृत्तिः अर्थात् नाट्यम् नाट्ये अर्थे वर्तते तत्र अत्र नाट्ये अर्थे नास्ति अत्र कस्मिन् अर्थे अस्ति इति ग्रन्थकारः वक्ष्यति यत्कारिषु नटव्यपदेशः यत्कारिषु अर्थात् नाट्यकारिषु नाट्यं ये कुर्वन्ति अभिनयन्ति ते के भवन्ति नटाः भवन्ति तेषां कृते नटः इति व्यपदेशो भवति व्यवहारो भवति ये नटाः सन्ति तेषां यत् कार्यं नाट्यम् अस्ति तस्मिन् नाट्ये अर्थे तत्र नट नृत्यौ इति पूर्वम् उक्तस्य धातोः अर्थः नाट्यं किं भवति उच्यते वाक्यार्थाभिनयो नाट्यं नाट्ये नटेन वाक्यार्थानाम् अभिनयः क्रियते यानि यानि वाक्यानि तस्मिन् काले नाट्य काले उच्चार्यन्ते तेषां तेषां वाक्यानां ये अर्थाः भवन्ति तम अर्थम् अनुसृत्य नटः नाट्यं वितनोति तेन नाट्येन वाक्यार्थस्य सूचना प्राप्यते वाक्यार्थो ज्ञायते दर्शकैः श्लोकाः उच्चार्यन्ते अथवा गद्यानि उच्चार्यन्ते तेषां ये अर्थाः भवन्ति तदर्थानुसारं नटः नाट्य व्यवहारं करोति अत्र वाक्यार्थस्य अभिनयो भवति घटादौ तु नृत्यं नृत्यं च अर्थः अत्र अस्मिन् प्रकरणे घटादौ यः नट नृत्यौ इति पाठः वर्तते अत्र पठितस्य धातोः यः अर्थः नृत्तिः तस्य नृत्येः अर्थः नाट्यं नृत्यं नृत्यं च अर्थद्वयम् एकः अर्थः नृत्यम् अपरः अर्थः नृत्यम् अनयोः अपि कश्चन भेदो वर्तते तं भेदम् अग्रे
विवृणोति ग्रंथकारः। घटादौ तु नृत्यं नृत्यं च अर्थः यत् कार्येषु नर्तक व्यपदेशः। नृत्यं यः करोति सः भवति नर्तकः, नर्तकस्य कार्यं भवति नृत्यं। नृत्यम् अपि यः करोति सोऽपि उच्यते नर्तकः। नर्तकस्यैव कार्यद्वयं, नृत्यम् अपि नृत्यम् अपि। घटादौ तु नृत्यं नृत्यं च अर्थः यत् कार्येषु नर्तक व्यपदेशः। यत् कार्येषु नृत्यकार्येषु अपि नृत्यकार्येषु अपि नर्तकः इति व्यपदेशो भवति, व्यवहारो भवति। इदानीं नृत्यं किं भवति इति वक्तव्यं। तत्र उच्यते पदार्थाभिनयो नृत्यं। नाट्ये तु वाक्यार्थाभिनयो भवति, किन्तु नृत्ये पदार्थानाम् अभिनयो भवति। पदार्थाः प्रदर्श्यन्ते नृत्यमाध्यमेन। तर्हि नृत्यं किं भवति? उच्यते गात्र विक्षेप मात्रं नृत्यं। नृत्ये न वाक्यार्थाभिनय न पदार्थाभिनय, किन्तु केवलं शरीरस्य तेषां तेषाम् अंगानां संचालनं भवति। गात्रस्य शरीरस्य विक्षेपः संचालनं भवति। एवं च नृत्ये नृत्ये च अर्थे अत्र पठितो धातु। एवं च उभयत्र पठितयोः धातुः अर्थभेदः संजातः। तेन नाट्ये अर्थे यः पूर्वं पठितः धातुः वर्तते स मित् नास्ति, अतः तस्य अणिचि रूपं भवति नाटयति। अत्र पठितो यो धातुः नृत्ये नृत्ये च अर्थे अयं मित् अस्ति घटादित्वात्, अतः अस्य अणौ उपधाह्रस्वो भवति, अस्य रूपं भवति नटयति। केचित्तु घटादौ नट नतौ इति पठन्ति। अन्ये केचन व्याख्याकाराः अत्र घटादौ नतौ इत्यस्मिन् अर्थे धातोः पाठं मन्यन्ते। नतिः नमनं, नमने अर्थे अर्थभेदं कुर्वन्ति। गतौ इत्यन्ये अन्ये केचन गतौ अर्थे मन्यन्ते। णोपदेश पर्युदास वाक्ये भाष्यकृता नाटी इति दीर्घ पाठात् घटादिर अणोपदेश एव। ये केचन अणोपदेशं नट नतौ इति वदन्ति, तेषां प्रत्याख्यानं क्रियते ग्रंथकारेण अनेन। अयं धातुः अणोपदेश एव वर्तते, न तु अणोपदेशः। उपदेशे दन्त्यः नकारो नास्ति, अपितु मूर्धन्यः णकार एव अस्ति। पश्चात् अणोनः इति सूत्रेण नकारस्य नत्वं भवति। कुत्र? यः घटादिः अस्ति तत्र। प्रमाणं किम्? अयं धातुः अणोपदेश एव अस्ति इत्यत्र किं प्रमाणं? तत्र प्रमाणं दीयते अणोपदेश पर्युदास वाक्ये भाष्यकृता नाटी इति दीर्घ पाठात्। अणोपदेशास्त्वनर्द नाटी नाथ नाद नंद नक्क नृ नृतः इति अणोपदेश वाक्यम् अस्ति। अस्माभिः कथं ज्ञायेत के धातवः उपदेशे अणोपदेशाः सन्ति, के वा अणोपदेशाः न सन्ति इत्यस्मिन् विषये इयं कारिका उक्ता। इणोपदेशाः सन्ति, नकारादयः ये धातवः सन्ति ते सर्वेपि अणोपदेशाः सन्ति, कांश्चन धातून् विहाय। कान् धातून् विहाय? केचन धातवः सन्ति ये अणोपदेशाः न सन्ति। ते के सन्ति? अनर्द नाटी नाथ नाद नंद नक्क नृ। अ इति आदौ पर्युदासार्थम् उक्तम्। नाटी नाथ नाद नंद नक्क नृ नृत एते धातवः अणोपदेशाः
न सन्ति। अन्ये सर्वेपि नकारादयः धातवः उपदेशे णकारादयः एव सन्ति, णोपदेशाः एव सन्ति। तत्र नाटि इति उक्तम्। नाटि इत्यस्य पर्युदासः उक्तः। नाटिः णोपदेशः। तो नाटिः रूपं कस्य भविष्यति? घटादौ पठितस्य तु न भविष्यति। घटादौ धातुः मित् वर्तते, मित्वात् तस्य णौ उपधाहरस्वो भवति, अतः तस्य रूपं भविष्यति नटी। नटी इत्यस्य पर्युदासो नास्ति, पर्युदासः अस्ति नाटी इत्यस्य। तर्हि घटादि भिन्नः यः धातुः पूर्वं पठितः अन्यत्र वा पठितः स भवितुम् अर्हति अणोपदेशः। अयं घटादिस्तु णोपदेश एव, अस्य विषये कश्चन संदेहो नास्ति। अतः ये वदन्ति नट नतौ इति अणोपदेशं पाठं तेषां मतम् अग्राह्यम्, अस्वीकरणीयम्। णोपदेश पर्युदास वाक्ये किमस्ति? णोपदेश पर्युदास वाक्यं णोपदेशास्त्वनर्दनाटिनाथ नंद नक्क नृन्दितः इत्यस्मिन् वाक्ये भाष्यकृता नाटि इत्यस्य दीर्घपाठात्। नाटि इति पठितं दीर्घ आकार सहितः पाठः अस्ति। तेन घटादिः, घटादौ यो धातुः स तु मित् वर्तते, स दीर्घाकारवान् न भवितुम् अर्हति, अतः सः णोपदेश एव अस्ति, न तु णोपदेश भिन्नः। एवं प्रकारेण नट इत्यस्य धातोः व्याख्यानं जातं। विशेषतः तदर्थस्य रूपाणि उक्तानि अस्य धातोः। सर्वेषु लकारेषु नहीं, रूपाणि लटि नटति लिटि ननाट नेटतु नेटु उक्तानि सन्ति, भवद्भिः विस्मृतम् उक्तानि। भवतु नाम नटिता नटिष्यति, नटतु अनटत्, नटेत् नट्यात्, अनटीत् अनाटीत्, अनटिष्यत्। अग्रे ष्टक प्रतिघाते अयं शोपदेशः अस्ति। धात्वादेः शः सः मूर्धन्यस्य षकारस्य दन्त्यः आदेशो भवति। षकारे गते तन्निमित्तकः टकारोऽपि निवर्तते, तर्हि स्तक इति धातुः जायते। तस्य रूपाणि स्तकति, लिटि तस्ताक तस्तकतु तस्तकु, स्तकिता स्तकिष्यति, स्तकतु अस्तकत, स्तकेत स्तक्यात्, अस्तकीत अस्ताकीत, अस्तकिष्यत। चक तृप्तौ, तृप्तौ अर्थे चक धातु। रूपाणि चकति, चचाक चेकतु चेकुः, चकिता चकिष्यति, चकतु अचकत, चकेत चक्यात्, अचाकीत अचकीत, अचकिष्यत। तृप्ति प्रतिघातयोः पूर्वं पठितस्य तृप्ति मात्रे मित्वार्थोऽनुवादः। अयं धातुः अपि पूर्वं पठितः अस्ति, परन्तु पूर्वं तृप्ति प्रतिघातयोः द्वयोः अर्थयोः पठितः अस्ति। अत्र केवलं तृप्तौ अर्थे पठितः। अयं धातुः तस्यैव पूर्वं पठितस्य केवलम् अनुवादः अस्ति, अपूर्वो धातुः नास्ति। अत्र पाठेन किं भवति? तृप्तौ अर्थे मित् संज्ञा भवति, मित्वात् णौ उपधाहर्षो भवति, तेन णौ चकयति इति रूपं भविष्यति। प्रतिघाते अर्थे तु मित्वाभावात् ह्रस्व न भवति, चाकयति इति रूपं भवति। तदेव उक्तं तृप्ति प्रतिघातयोः पूर्वं पठितस्य तृप्ति मात्रे मित्वार्थोऽनुवादः। केवलं तृप्तौ अर्थे मित् संज्ञा भवति, एतदर्थम् अत्र अनुवादः कृतः। आत्मनेपदिषु पठितस्य परस्मैपदिषु अनुवादात् परस्मैपदम्। किंच पूर्वम् आत्मनेपदिषु पाठः अस्ति, अत्र
परस्मैपदीनां धातूनां मध्ये पाठात् अत्र पठितः धातुः परस्मैपदी भवति। अग्रे कखे हसने, हासे अर्थे कख धातुः वर्तते। गढ़वाली भाषायां कख भवति कुत्र इत्यस्मिन् अर्थे बाहुल्येन प्रयोगः भवति कख इति शब्दस्य। गढ़वाली भाषिणो जनाः कख इति शब्दस्य प्रयोगं प्राचुर्येण कुर्वन्ति। अयं धातुः अस्ति हास्य अर्थे एदित् वर्तते। अयं कखे इत्यत्र एकारस्य इत् संज्ञा अस्ति, एदित्वस्य फलम् अस्ति हम्यन्त क्षण श्वस जागृणे श्वेदिताम् इति सूत्रेण वृद्ध्यभावः। लुङि वृद्धिर्निषेधः क्रियते। तर्हि रूपाणि कखति लिटि चकाख चकखतु चकखु चकखिथ चकखथु चकख चकाख चकख चकखिव चकखिव कखिता कखिष्यति कखतु अकखत कखेत कख्यात अकाखित अकखित इति रूपद्वयं न। कुतः वृद्धेर निषेधा, वृद्धि निषेधार्थम सूत्रम वर्तते। हम्यन्त क्षण श्वस जागृणि श्वेदिताम् अकारान्तानां मकारान्तानां यकारान्तानां क्षण श्वस जाग्री एतेषां ण्यन्तानां श्वी इति धातोः एदितां च धातूनां वृद्धिर्न भवति। परस्मैपदे इडादौ शिचि वृद्धि निषेधः क्रियते। अयम् एदित् वर्तते, अतः एदित्वात् वृद्धि निषेधे एकमेव रूपम् अकखित इति। तदेव उक्तं ग्रन्थकारिणः सर्वं स्मार्यते, न विस्मरन्तु छात्राः इति स्मार्यते। एदित्वात् न वृद्धिः, एदित्वात् वृद्धि निषेधः संजातः अकखित इति एकमेव रूपम्। एवं अग्रेपि केचन धातवः सन्ति एदितः, तेषामपि लुङि एकमेव रूपं भविष्यति। रगे शङ्कायाम् अर्थे वर्तते। रूपाणि रगति रराग रेगतुः रेगुः रगिता रगिष्यति रगतु अरगत रगेत रग्यात अरगीत न तो अरागीत। अरगीत इति एकमेव रूपम् अरगिष्यत। एवं लगे संगे, संगे अर्थे लगे धातुः वर्तते। लगति हिंदी भाषायां उच्यते लगता है, अत्र संगे अर्थे वर्तते। हिंदी भाषायां लगता है इत्यस्य अर्थः प्रतीयते, अत्र लगति अर्थात् संगतिं करोति। प्रतीतिः अपि अर्थो भवितुम् अर्हति धातूनाम् अनेकार्थत्वात्। लगति ललाग लेगतुः लेगुः लगिता लगिष्यति लगतु अलगत लगेत लग्यात अलगीत अलगिष्यत। एवं रगे लगे शगे ष्टगे संवरणे चत्वारः धातवः सन्ति संवरणे अर्थे। क्रमशः रूपाणि प्रथमः धातुः वर्तते रगे, रेप सहितः वर्तते। रूपाणि रगति जहराग जहरगतुः जहरगुः रगिता रगिष्यति रगतु अहरगत रगेत रग्यात अहरगीत अहरगिष्यत। एवं लगे इत्यस्य लगति जहलाग जहलगतुः जहलगुः लगिता लगिष्यति लगतु अहलगत लगेत लग्यात अहलगीत अहलगिष्यत। शगे ष्टगे
हेतौ शोपदेशौ स्तः धात्वादेः शासः इति मूर्धन्यस्य दन्त्यः भवति। ष्टगे इत्यत्र मूर्धन्यषकारे निवृत्ते ष्टुत्वस्य निवृत्तिर्भवति। तर्हि एकः धातुः सग धातुः सगति ससाग सेगतुः सेगुः सगिता सगिष्यति सगतु असगत सगेत सग्यात असगीत असगिष्यत। स्तग इत्यस्य स्तगति तस्ताग तस्तगतुः स्तग स्थगिता स्थगिष्यति स्थगतु अस्थगत स्थगेत स्थग्यात अस्थगीत अस्थगिष्यत। भवतु अत्रैव भवतु पाठविरामः। ओम शांति शांति शांति।